श्रीमद्वाल्मीकि रामायणं किष्किन्धाकाण्डम् एकषष्टितमः सर्गः। ततस्तद्दारुणं कर्म दुष्करं सहसा कृतम् आचचक्षे मुनेः सर्वं सूर्य अनुगमनं तथा भगवन् व्रणयुक्तत्वात् लज्जया च आकुलेन्द्रियः परिश्रान्तः न शक्नोमि वचनं परिभाषितुम् अहं चैव जटायुश्च संघर्षात् गर्वमोहितौ आकाशं पतितौ दूरात् जिज्ञासन्तौ पराक्रमं कैलासशिखरे बद्ध्वा मुनीनामग्रतः पणं रविः स्याद् अनुयातव्यः यावदस्तं महागिरिम् अपि आवां युगपत् प्राप्तौ अपश्याव महीतले रथचक्रप्रमाणानि नगराणि पृथक् पृथक् क्वचित् वादित्रघोषश्च क्वचित् भूषणनिस्वनः गायन्तीः स्म अङ्गनाः बह्वीः पश्यावः रक्तवाससः तूर्णमुत्पत्य च आकाशमादित्य पदम् आस्थितौ आवाम् आलोकयावः तद् वनं शाद्वलसंस्थितम् उपलैः इव सञ्चन्ना दृश्यते भूः शिलोचयैः आपगाभिश्च संवीता सूत्रैः इव वसुन्धरा हिमवांश्चैव विन्ध्यश्च मेरुश्च सुमहागिरिः भूतले सम्प्रकाशन्ते नागा इव जलाशये तीव्रः स्वेदश्च खेदश्च भयं च आसीत् तदा आवयोः समाविशतमोहश्च ततो मूर्छा च दारुणा न च दिज्ञायते याम्याः न च आग्नेयी न वारुणी युगान्ते नियतः लोकः हतः दग्ध इव अग्निना मनश्च मे हतं भूयश्चक्षुः प्राप्य तु संश्रयं यत्नेन मगता हि अस्मिन् मनः सन्धाय चक्षुषी यत्नेन मगता भूयः भास्करः प्रतिलोकितः तुल्यपृथ्वीप्रमाणेन भास्करः प्रतिभातिनौ जटायुः माम् अनापृच्छ्य निपपात महीं ततः तं दृष्ट्वा तूर्णमाकाशात् आत्मानं मुक्तवान् अहं पक्षाभ्यां च मया गुप्तः जटायुः न प्रदह्यत प्रमादात् तत्र निर्दग्धः पतन् वायुपतात् अहम् आशङ्के तं निपतितं जनस्थाने जटायुषम् अहं तु पतितः विन्द्ये दग्धपक्षः जडीकृतः राजा च हीनः भ्रात्रा च पक्षाभ्यां विक्रमेण च सर्वदा मर्तुमेव इच्छन् पतिष्ये शिखराद्गिरेः। इतिहासे श्रीमद् रामायण वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे एकषष्टितमः सर्गः। सीतारामाभ्यां नमः। द्विषष्टितमः सर्गः। एवं मुक्त्वा मुनिश्रेष्ठम् अरुदं पुरुषदुःखितः अथ ध्यात्वा मुहूर्तं च भगवान् इदम् अब्रवीत् पक्षौ च ते प्रपक्षौ च पुनः अन्यौ भविष्यतः चक्षुषी चैव प्राणाश्च विक्रमश्च बलं च ते पुराणे सुमहत् कार्यं भविष्यं हि मया श्रुतं दृष्टं मे तपसा चैव श्रुत्वा च विदितं मम राजा दशरथो नाम कश्चित् इक्ष्वाकुवर्धनः तस्य पुत्रः महातेजा रामः नाम भविष्यति अरण्यं च सह भ्रात्रा लक्ष्मणेन गमिष्यति तस्मिन् अर्थे नियुक्तः सन् पित्रा सत्यपराक्रमः नैऋतः रावणो नाम तस्य भार्यां हरिष्यति राक्षसेन्द्रः जनस्थाने अवध्यः सुरदानवैः सा च कामैः प्रलोभयन्ती भक्ष्यैः भोज्यैश्च मैथिली न भोक्ष्यति महाभागाः दुःखमग्ना यशस्विनी परम अन्नं च वैदेह्या ज्ञात्वा दास्यति वासवः यदन्नम् अमृतप्रख्यं सुराणामपि दुर्लभं तदन्नं मैथिली प्राप्य विज्ञाय इन्द्रात् इदं तु इति अग्रमुद्धृत्य रामाय भूतले निर्वपिष्यति यदि जीवति मे भर्ता लक्ष्मणो वापि देवरः देवत्वं गच्छतो वापि तयोः अन्नम् इदं तु इति एष्यन्ति प्रेषिताः तत्र रामदूताः प्लवङ्गमाः अखेया राममहिषी त्वया तेभ्यः विहङ्गम सर्वथा तु न गन्तव्यम् ईदृशः क्व गमिष्यसि देशकालो प्रतीक्षस्व पक्षौ त्वं प्रतिपत्स्यसे उत्सहेयम् अहं कर्तुम् अद्यैव त्वां सपक्षकम् इहस्तः त्वं हि लोकानां हितं कार्यं करिष्यसि त्वया अपि खलु तत्कार्यं तयोश्च नृपपुत्रयोः ब्राह्मणानां गुरूणां च मुनीनां वासवस्य च इच्छामि अहमपि द्रष्टुं भ्रातरो रामलक्ष्मणौ न इच्छे चिरं धारयितुं प्राणां त्यक्षे कळेवरं महर्षिस्तो अब्रवीद्देवं दृष्टतत्त्वार्थदर्शनः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे द्विषष्टितमः सर्गः। सीतारामाभ्यां नमः।
त्रिषष्टितमः सर्गः। एतैः अन्यैश्च बहुभिः वाक्यैः वाक्यविशारदः मां प्रशस्य अभ्यनुज्ञाप्य प्रविष्टः स स्वम् आलयं कन्दरातो विसर्पित्वा पर्वतस्य शनैः शनैः अहं विन्ध्यं समारुह्य भवतः प्रतिपालये अद्य तु एतस्य कालस्य वर्षं स अग्रशतं गतं देशकालप्रतीक्षो अस्मि हृदि कृत्वा मुनेः वचः महाप्रस्थानमासाद्य स्वर्गते तु निशाकरे मां निर्दहति संतापः वितर्कैः बहुभिः वृतम् उदितां मरणे बुद्धिं मुनिवाक्यैः निवर्तये बुद्धिः या तेन मे दत्ता प्राणानां रक्षणे मम सा मे अपनयते दुःखं दीप्त इव अग्निशिखा तमः बुद्ध्यता च मया वीर्यं रावणस्य दुरात्मनः पुत्रः सन्तर्जितः वाग्भिः न त्राता मैथिली कथं तस्याः विलपितं श्रुत्वा तौ स सीता वियोजितौ न मे दशरथस्नेहात् पुत्रेण उत्पादितं प्रियं तस्य तु एवं ब्रुवाणस्य संहतैः वानरैः सह उत्पेततुः तदा पक्षौ समक्षं वनचारिणां स दृष्ट्वा स्वां तनुं पक्षैः उद्गतैः अरुणच्छदैः प्रहर्षम् अतुलं लेभे वानरांश्च इदमब्रवीत् निशाकरस्य राजश्रेः प्रसादात् अमितवोजसः आदित्य रश्मिनिर्दग्धौ पक्षौ पुनरुत्पतितौ यौवने वर्तमानस्य मम आसीत् यः पराक्रमः तमेव अद्यावगच्छामि बलं पौरुषमेव च सर्वथा क्रियतां यत्नः सीताम् गमिष्यथ पक्षलाभः मम अयं वः सिद्धिप्रत्ययकारकः इत्युक्त्वा तान् हरीन् सर्वान् सम्पाद्य पदगोत्तमः उत्पपातगिरेः शृङ्गात् जिज्ञासुः खगमः गतिं तस्य तद्वचनं श्रुत्वा प्रतिसंहृष्टमानसाः बभूवुः हरिशार्दूलाः विक्रम अभ्युदय उन्मुखाः अथ पवनसमानविक्रमाः प्लवगवराः प्रतिलब्धपौरुषाः अभिमुखां दिशं ययुः जनकसुता परिमार्गण उन्मुखाः। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 3षष्टितमः सर्गः। सीतारामाभ्यां नमः। सर्गः आख्याताग्रद्रराजेन समुत्प्लुत्य प्लवङ्गमाः संगताः प्रीतिसंयुक्ताः विनेदुः सिंहविक्रमाः सम्पातेः वचनं श्रुत्वा हरयः रावणक्षयं हृष्टाः सागरमाजग्मुः सीता दर्शनकाङ्क्षिणः अभिगम्य तु तं देशं ददृशुः भीमविक्रमाः कृष्णं लोकस्य मखतः प्रतिबिम्बम् अवस्थितं दक्षिणस्य समुद्रस्य सम् आसाद्य उत्तरां दिशं सन्निवेशं ततश्चक्रुः हरिवीराः महाबलाः प्रसुप्तम् इव च अन्यत्र क्रीडन्तम् इव च अन्यतः क्वचित् पर्वतमात्रैश्च जलराशिभिः आवृतं सङ्कुलं दानवेन्द्रैश्च पातालतलवासिभिः रोमहर्षकरं दृष्ट्वा विषेदुः कपिकुञ्जराः आकाशम् इव दुष्पारं सागरं प्रेक्ष्य वानराः विषेदुः सहिताः सर्वे कथं कार्यम् इति ब्रुवन् विषण्णां वाहिनीं दृष्ट्वा सागरस्य निरीक्षणात् आश्वासयामास हरीन् भयार्तान् हरिसत्तमः न विषादे मनः कार्यं विषादः दोषवत्तरः विषादः हन्ति पुरुषं बालं क्रुद्धैव उरगः यो विषादं प्रसहते विक्रमे समुपस्थिते तेजसा तस्य हीनस्य पुरुषार्थः न सिद्ध्यति तस्यां रात्र्यां व्यतीतायाम् अङ्गदः वानरैः सह हरिवृद्धैः समागम्य पुनर्मन्त्रम् अमन्त्रयत् सा वानराणां द्विजिनी परिवार्य अङ्गदं बभौ वासवं परिवार्य इव मरुतां वाहिनी स्थिता को अन्यः तां वानरीं सेनां शक्तः स्तम्भयितुं भवेत् अन्यत्र वालितनयात् अन्यत्र च हनुमतः ततस्तान् हरिवृद्धांश्च तच्च सैन्यम् अरिन्दमः अनुमान्य अङ्गदः श्रीमान् वाक्यम् अर्थवत् अब्रवीत् क इदानीं महातेजाः लङ्घयिष्यति सागरं कः करिष्यति सुग्रीवं सत्यसन्धम् अरिन्दमं को वीरः योजनशतं लङ्घयेत प्लवङ्गमः इमांश्च यूथपान् सर्वान् मोचयेत् को महाभयात् कस्य प्रसादात् दारांश्च पुत्रांश्चैव गृहाणि च इतो निवृत्ताः पश्येम सिद्धार्थाः सुखिनो वयम् कस्य प्रासादात् रामं च लक्ष्मणं च महाबलम् अभिगच्छेम सम्मृष्टाः सुग्रीवं च मनोकसं यदि कश्चित् समर्थः वा वः सागरप्लवने हरिः स ददातु इह नः शीघ्रं पुण्याम् अभय दक्षिणाम् अङ्गदस्य वच श्रुत्वा न कश्चित् किञ्चिदब्रवीत्
स्तिमिता इव अभवत् सर्वाः सा तत्र हरिवाहिनी पुनरेव अङ्गदः प्राह तान् हरीन् हरिसत्तमः सर्वे बलवतां श्रेष्ठाः भवन्तः दृढविक्रमाः व्यपदेशकुले जाताः पूजितश्चापि अभीष्टशः न हि वः गमने भङ्गः कदाचित् कस्यचित् भवेत् ब्रुवद्वं यस्य या शक्तिः प्लवने प्लवऋषभाः इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 64तमः सर्गः। सीतारामाभ्यां नमः। 65तमः सर्गः। अथ अङ्गदवचः श्रुत्वा ते सर्वे वानरऋषभाः स्वं स्वं गतौ समुत्साहम् ऊचुस्तत्र यदाक्रमं गजो गवाक्षः गवयः शरवः गन्धमादनः मैन्दश्च द्विविधश्चैव सुषेणः जाम्बवांस्तथा आबभाषे गजः तत्र प्लवेयं 10 योजनं गवाक्षः योजनानि आह गमिष्यामि इति 20 शरभः वानरः तत्र वानरान् स्थानुवाचः 30 तु गमिष्यामि योजनानां प्लवङ्गमाः ऋषभः वानरः तत्र वानरान् तानुवाचः 40 गमिष्यामि योजनानां न संशयः वानरांस्तु महातेजाः अब्रवीत् गन्धमादनः योजनानां गमिष्यामि 50 न संशयः मैन्दस्तु वानरः तत्र वानरान् तानुवाचः योजनानां परं 60 अहं प्लवितुमुत्सहे ततस्तत्र महातेजा द्विविधः प्रत्यभाषत गमिष्यामि न सन्देहः 70 योजनानि अहं शुषेण तु महातेजाः सत्ववान् कपिसत्तमः 80 प्रतिजाने अहं योजनानां पराक्रमे तेषां कथयतां तत्र सर्वान् स्थान् अनुमान्य च ततो वृद्धतमः तेषां जाम्बवान् प्रत्यभाषत पूर्वमस्माकम् अपि आसीत् कश्चित् गतिपराक्रमः न ते वयं वयसः पारम् अनुप्राप्ताः स्म साम्प्रतं किन्तु नैवं गते शक्यम् इदं कार्यम् उपेक्षितुं यदर्थं कपिराजश्च रामश्च कृतनिश्चयौ साम्प्रतं कालमस्माकं या गतिः तां निबोधत 90 योजनानां तु गमिष्यामि न संशयः तां च सर्वान् हरिश्रेष्ठान् जाम्बवान् इदम् अब्रवीत् न खलु एतावद् एव आसीत् गमने मे पराक्रमः मया वैरोचने यज्ञे प्रभविष्णुः सनातनः प्रदक्षिणीकृतः पूर्वं क्रममाणः त्रिविक्रमम् स इदानीमहं वृद्धः प्लवने मन्दविक्रमः यौवने च तदा आसीत् मे बलम् अप्रतिमं परं सम्प्रति एतावदेव अद्य शक्यं मे गमने स्वतः न एतावता च संसिद्धिः कार्यस्य अस्य भविष्यति अथ उत्तरम् उदारार्थम् अब्रवीत् अङ्गदः तदा अनुमान्य तदा प्राज्ञः जाम्बवन्तं महाकविः अहम् एतद् गमिष्यामि योजनानां 100 महत् निवर्तने तु मे शक्तिः स्यात् न वेति न निश्चितौ तमुवाच हरिश्रेष्ठं जाम्बवान् वाक्यकोविदः ज्ञायते गमने शक्तिः तव हरिहृच्छ सत्तम कामं 100 वा न हि एष विधिरुच्यते योजनानां भवान् शक्तः गन्तुं प्रतिनिवर्तितुं न हि प्रेषयिता तात स्वामी प्रेष्यः कथञ्चन भवता अयं जनः सर्वः प्रेष्यः प्लवगसत्तम भवान् कुलत्रम् अस्माकं स्वामी भावे व्यवस्थितः स्वामी कलत्रं सैन्यस्य गतिः एषा परन्तमः अपि वै तस्य कार्यस्य भवान् मूलमरिन्दमः तस्मात् कलत्रवत् तात प्रतिपाल्यः सदा भवान् मूलमर्थस्य संरक्ष्यं येष कार्यविदां नयः मूले हि सति सिद्ध्यन्ति गुणाः सर्वे फलोदयाः तद्भवानस्य कार्यस्य साधनं सत्यविक्रम बुद्धिविक्रमसम्पन्नः हेतुः अत्र परन्तप गुरुश्च गुरुपुत्रश्च त्वं हीनः कपिसत्तम भवन्तमाश्रित्य वयं समर्थाः हि अर्थसाधने उक्तवाक्यं महाप्राज्ञं जाम्बवन्तं महाकपिः प्रत्युवाच उत्तरं वाक्यं वालिसूनुः अथ अङ्गदः यदि न अहं गमिष्यामि न अन्यः वानरपुङ्गवः पुनः खलु इदम् अस्माभिः कार्यं प्रायोपवेशनं न हि अकृत्वा हरिपतेः सन्देशं तस्य धीमतः तत्रापि गत्वा प्राणानां न पश्ये परिरक्षणं स हि प्रसादे च अत्यर्थकोपे च हरिरीश्वरः अतीत्य तस्य सन्देशं विनाशः गमने भवेत् तत्तथा हि अस्य कार्यस्य न भवति अन्यथा गतिः तद्भवानेव दृष्टार्थः सञ्चिन्तयितुम् अर्हति सः अङ्गदेन तदा वीरः प्रत्युक्तः
प्लवगर्षभः जाम्बवान् उत्तमं वाक्यं प्रोवाच इदं ततो अङ्गदं तस्य ते वीरकार्यस्य न किञ्चित् परिहास्यते एष संचोदयामि येनं यः कार्यं साधयिष्यति ततः प्रतीतं प्लवतां वरिष्ठम् एकान्तम् आश्रित्य सुख उपविष्टम् संचोदयामास हरिप्रवीरः हरिप्रवीरं हनुमन्तमेव। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 65तमः सर्गः। सीतारामाभ्यां नमः। षष्ठितमः सर्गः। अनेकशतसाहस्रीं विषण्णां हरिवाहिनीं जाम्बवान् समुदीच्य एवं हनुमन्तम् अथ अब्रवीत् वीरवानरलोकस्य सर्वशास्त्रविदाम्बर तूष्णीम् एकान्तमाश्रित्य हनुमन् किं न जल्पसि हनुमन् हरिराजस्य सुग्रीवस्य समो हि असि रामलक्ष्मणयोश्चापि तेजसा च बलेन च अरिष्टनेमिनः पुत्रः वैनतेयः महाबलः गरुत्मानिव विख्यातः उत्तमः सर्वपक्षिणां बहुशः हि मया दृष्टः सागरे स महाबलः भुजङ्ग अनुद्धरन् पक्षी महाबाहुः महाबलः पक्षयोः यद्बलं तस्य भुजवीर्यबलं तव विक्रमश्चापि वेगश्च न तेन अपहीयते बलं बुद्धिश्च तेजश्च सत्वं च हरिपुङ्गव विशिष्टं सर्वभूतेषु किम् आत्मानं न सज्जसे अप्सरासां श्रेष्ठा विख्याता पुञ्जिकस्थला अंजना इति परिख्याता पत्नी केसरिणो हरेः विख्याता त्रिषु लोकेषु रूपेण अप्रतिमा भुवि अभिशापात् अबुद्धात् कपित्वे कामरूपिणी दुहिता वानरेन्द्रस्य कुञ्जरस्य महात्मनः मानुषं विग्रहं कृत्वा रूपयौवनशालिनी विचित्रमाल्याभरणा कदाचित् सौमधारिणी अचरत् पर्वतस्य अग्रे प्रावृड् अम्बुदसन्निभे तस्या वस्त्रं विशालाक्ष्याः पीतं रक्तदशं शुभं स्थितायाः पर्वतस्य अग्रे मारुतो अपाहरत् शनैः स ददर्श ततस्तस्याः वृत्तौ ऊरु सुसंहतौ स्तनौ च पीनौ सहितौ सुजातं चारु च आननं ताम्बलात् आयतश्रोणीं तनुमद्यां यशस्विनीं दृष्ट्वा एव शुभसर्वाङ्गीं पवनः काममोहितः स ताम्बुजाभ्यां दीर्घाभ्यां पर्यश्वजत मारुतः मन्मथ आविष्ट सर्वाङ्गः गतात्मा ताम् अनिन्दिताम् सा तु तत्रैव सम्भ्रान्ता सुव्रता वाक्यम् अब्रवीत् एकपत्नी व्रतमिदं कः नाशयितुम् इच्छति अञ्जनाया वचः श्रुत्वा मारुतः प्रत्यभाषत न त्वां हिंसामि शुश्रोणि मा भूते मनसो भयं मनसा अस्मि गतो यत् त्वां परिष्वज्य यशस्विनी वीर्यवान् बुद्धिसम्पन्नः तव पुत्रः भविष्यति महत्सत्त्वः महातेजा महाबलपराक्रमः लङ्घने प्लवने चैव भविष्यति मया समः एवमुक्त्वा ततस्तुष्टा जननी ते महाकफे गुहायां त्वां महाबाहो प्रजज्ञे प्लवगर्षभ अभ्युत्थितं ततः सर्वं बालो दृष्ट्वा महावने फलं च इति जिगृक्षुः त्वम् उत्प्लुत्य अभ्युत्पथः दिवं शतानि त्रीणि गत्वा अथ योजनानां महाकपे तेजसा तस्य निर्धूतः न विषादं गतः ततः त्वामपि उपगतं तूर्णम् अन्तरिक्षं महाकपे क्षिप्तम् इन्द्रेण ते वक्त्रं कोपाविष्टेन तेजसा तथा शैलाग्रशिखरे वामो हनुः अभज्यत ततो हि नामधेयं ते हनुमान् इति कीर्तितं ततस्त्वां निहतं दृष्ट्वा वायुर्गन्धवः स्वयं त्रैलोक्यं वृषसंक्रुद्धः नवो वै प्रभञ्जनः सम्भ्रान्ताश्च सुराः सर्वे त्रैलोके शुभिते सति प्रासादयन्ति संक्रुद्धं मारुतं भुवनेश्वराः प्रासादिते च पवने ब्रह्मा तुभ्यं वरं ददौ अशस्त्रवद्यतां तात समरे सत्त्वविक्रम वज्रस्य च निपातेन वीरुजं त्वां समीक्ष्य च सहस्रनेत्रः पीतात्मा ददौ ते वरम् उत्तमं स्वच्छन्दतश्च मरणं तव स्यात् इति वै प्रभो स त्वं केसरिणः पुत्रः क्षेत्रजः भीमविक्रमः मारुतस्य उरससः पुत्रः तेजसा चापि तत्समः त्वं
त्वं हि वायुसूतो वत्स प्लवने चापि तत्समः वयम् अद्य गतप्राणाः भवान् अस्मासु साम्प्रतं दाक्ष्य विक्रमसम्पन्नः कविराज इव अपरः त्रिविक्रमे मया तातः स शैलवनकानना त्रिसप्तकृत्वा पृथ्वी प्रतिक्रान्ता प्रदक्षिणं तथा च औषधयः अस्माभिः सञ्चिताः देवशासनात् निर्मत्यम् अमृतं याभिः तदानीं नः महद्बलं स इदानीमहं वृद्धः परिहीनपराक्रमः साम्प्रतं कालम् अस्माकं भवान् सर्वगुणान्वितः तद्विजृम्भस्व विक्रान्त प्लवताम् उत्तमो हि असि त्वद्वीर्यं द्रष्टुकामाः हि सर्वाः वानरवाहिनी उत्तिष्ठ शार्दूल लङ्घयस्व महार्णवम् पराहि सर्वभूतानां हनुमन्या गतिः तव विषण्णा हरेः सर्वे हनुमन् किम् उपेक्षसे विक्रमस्व महावेग विष्णुस्त्रीन् विक्रमाणिव ततः कपीनां वृषभेन चोदितः प्रतीतवेगः पवनात्मजः कपिः प्रहर्षयन्तां हीरवीरवाहिनीं चकाररूपं महद् आत्मनः तदा इति श्रीमद् रामायणे वाल्मीकिआदिकाव्ये किष्किन्धाकाण्डे षष्ठीतमः सर्गः। सीतारामाभ्यां नमः। सप्तषष्टितमः सर्गः। तं दृष्ट्वा जृम्भमाणं ते क्रमितुं शतयोजनं वेगेन आपूर्यमाणं च सहसा वानरोत्तमं सहसा शोकमुत्सृज्य प्रहर्षेण समन्विताः विनेदुः तुष्टुमुः चापि हनुमन्तं महाबलं प्रकृष्टा विस्मिताश्चापि ते वीक्षन्ते समन्ततः त्रिविक्रमं कृत उत्साहं नारायणमिव प्रजाः संस्तूयमानः हनुमान् व्यवर्धत महाबलः समाविद्य चलाङ्गूलं हर्षात् बलमुपेयिवान् तस्य संस्तूयमानस्य वृद्धैः वानरपुङ्गवैः तेजसा आपूर्यमाणस्य रूपमासीदनुत्तमं यदा विजृम्भते सिंहः विवृत्ते गिरिगह्वरे मारुतस्य उरसः पुत्रः तदा सम्प्रतिजृम्भते अशोभतमुखं तस्य जृम्भमाणस्य धीमतः अम्बरीष उपमं दीप्तं विधूम इव पावकः हरिणाम् उत्थितः मद्यात् सम्प्रहृष्टतनूरुहः अभिवाद्य हरीन् वृद्धान् हनुमानिदमब्रवीत् आरुजन् पर्वताग्राणि हुताशन सखा अनिलः बलवान् अप्रमेयश्च वायुराकाशगोचरः तस्य अहं शीघ्रगस्य महात्मनः मारुतस्य औरसः पुत्रः प्लवनेन अस्मि तत्समः उत्सहेयं हि विस्तीर्णम् अलिकन्तम् इव अम्बरं मेरुं गिरिम् असङ्गेन परिगन्तुं सहस्रशः बाहुवेग प्रणुन्नेन सागरेण अहम् उत्सहे सम आप्लावयितुं लोकं पर्वत नदीह्रदं मम ऊर्जङ्गावेगेन भविष्यति समुत्थितमहाग्राहः समुद्रः वरुणालयः पन्नग अशनम् आकाशे पतन्तं पक्षिसेवितं वैनतेयम् अहं शक्तः परिगन्तुं सहस्रशः उदयात् प्रस्थितं वापि ज्वलन्तं रश्मिमालिनम् अनस्तमितम् आदित्यम् अहं गन्तुं स्वम् उत्सहे ततो भूमिम् असंस्पृष्ट्वा पुनरागन्तुम् उत्सहे प्रवेगेन एव महता भीमेन प्लवगर्षभाः उत्सहेयम् अतिक्रान्तुं सर्वान् आकाशगोचरान् सागरान् शोषयिष्यामि धारयिष्यामि मेदिनी पर्वतां चूर्णयिष्यामि प्लवमानः प्लवङ्गम हरिष्यामि ऊर्वेगेन प्लवमानः महार्णवं लतानां विविधं पुष्पं पादपानां च सर्वशः अनुयास्यति माम् अद्य प्लवमानं विहाय सा भविष्यति हि मे पन्ताः स्वातेः पन्ता इव अम्बरे चरन्तं घोरमाकाशम् उत्पतिष्यन्तम् एव च द्रक्ष्यन्ति निपतन्तं च सर्वभूतानि वानराः महामेरुप्रतीकाशं मां द्रक्ष्यध्वं प्लवङ्गमाः दिवमावृत्य गच्छन्तं ग्रसमानम् इव अम्बरं विदमिष्यामि जीमूतान् कम्पयिष्यामि पर्वतान् सागरं शोषयिष्यामि प्लवमानः समाहितः वैनतेयस्य वा शक्तिः मम वा मारुतस्य वा ऋते सुपर्णराजानं मारुतं वा महाबलं न तत् भूतं प्रपश्यामि यन्मां
प्लुतम् अनुव्रजेत् निमेषान्तरमात्रेण निरालम्बनम् अम्बरं सहसा निपतिष्यामि गणात् विद्युतिव उत्थिता भविष्यति हि मे रूपं प्लवमानस्य सागरं विष्णोः प्रक्रममाणस्य तदा त्रीन् विक्रमान् इव बुद्ध्या च अहं प्रपश्यामि मनश्चेष्टा च मे तथा अहं द्रक्ष्यामि वैदेहीं प्रमोदव्यं प्लवङ्गमाः प्रमोदध्वं प्लवङ्गमाः मारुतस्य समो वेगे गरुडस्य समोज्जवे अयुतं योजनानां तु गमिष्यामि इति मे मतिः वासवस्य स वज्रस्य ब्राह्मणो वा स्वयंभुवः विक्रम्य सहसा हस्तात् अमृतं तद् इह आनये लङ्कां वापि समुक्षिप्य गच्छेयम् इति मे मतिः तम् एवं वानरश्रेष्ठं अमितप्रभं प्रहृष्टा हरयः तत्र समुदैच्छन्त विस्मिताः तच्च अस्य वचनं श्रुत्वा ज्ञातीनां शोकनाशनम् उवाच परिसंहृष्टः जाम्बवान् प्लवगेश्वरः वीरकेसरिणः पुत्र वेगवान् मारुतात्मज ज्ञातीनां विपुलः शोकः त्वया तात प्रणाशितः तव कल्याणरुचयः कपिमुख्याः समागताः मङ्गलानि अर्थसिद्ध्यर्थं करिष्यन्ति समाहिताः ऋषीणां च प्रसादेन कपिवृद्धं एते कविवृद्धमतेन च गुरूणां च प्रसादेन सम्प्लव त्वं महार्णवं स्थास्यामः च एकपादेन यावद् आगमनं तव तद्वद्गतानि च सर्वेषां जीवनानि वनौकसां ततश्च हर्षार्दूलः तानुवाच वनौकसः को अपि लोके न मे वेगं प्लवने धारयिष्यति एतानि इह नगस्य अस्य शिलासङ्कटशालिनः शिखराणि महेन्द्रस्य स्थिराणि च महान्ति च येषु वेगं गमिष्यामि महेन्द्रशिखरेषु अहं नानाद्रुमविकीर्णेषु धातुनिष्पन्दशोभिषु एतानि मम वेगं हि शिखराणि महान्ति च प्लवतः धारयिष्यन्ति योजनान् अमितः शतम् ततस्तो मारुतप्रख्यः स हरिः मारुतात्मजः आरुरोहणः श्रेष्ठ महेन्द्रम् अरिमर्दनः वृतं नानाविधैः पुष्पैः मृगसेवितशाद्वलं लताकुसुमसम्बादं नित्यपुष्पफलद्रुमं सिंहदाशार्दूलसहितं मातङ्गसेवितं मत्तद्विजगुण उद्गुष्टं सलिल उत्पीडसङ्कुलं महद्भिः उश्रितं शृङ्गैः महेन्द्रं स महाबलः विचचार हरिश्रेष्ठः महेन्द्रसमविक्रमः पादाभ्यां पीडितः तेन महाशैलः महात्मना ररास सिंह अभिगतो महान् मत्त इव द्विपः मुमोच सलिल उत्पीडान् विक्रीर्ण शिलोच्छयः विस्त्रस्त मृगमातङ्गः प्रकम्पितमहाद्रुमः नानागन्धर्वमिथुनैः पाणसंसर्गकर्कशैः उत्पतद्भिः विहङ्गैश्च विद्याधरगणैरपि त्यज्यमानमहासानुः सन्निलीनमहोरगः शैलशृङ्गशिलोत्पातः तदा अभूत् स महागिरिः निःश्वसद्भिः तदा तैस्तु भुजगैः अर्धनिःसृतैः स पातक इव आभाति स तदा धरणीधरः ऋषिभिः त्राससम्भ्रान्तैः त्यज्यमानः शिलोचयः सीदन्महति कान्तारे सार्थहीन इव अद्वगः स वेगवान् वेगसमाहितात्मा हरिप्रवीरः परवीरहन्ता मनस्समादाय महानुभावः जगामलङ्का मनसा मनस्वी इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये किष्किन्धाकाण्डे 67तमः सर्गः श्रीकिष्किन्धाकाण्डं सम्पूर्णम्। सीतारामाभ्यां नमः।